ओम सर्वमंगलमंगल्य शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणी नमोस्तुते। ओम हिरण्यपात्रं मदः पूर्णं दधाति मथव्यसानीति एकधा ब्रह्मण उपहरति एकधैव यजमानायस्तेजो दधाति आनंदमंगलकर नीराजनं दर्शयामि नीराजनानान्तरं शुद्ध आचमनेयं समर्पयामि रक्षां धारयामि जय दुर्गा भवानी की। आसनी बैठ गेल आसनी बैठ गेल। ओम जातवेदसे समदाम समपरादि यतोनित हातकेकः समः परुषकत दुर्गाणि विश्वानाभेद सन्धिकृत आत्यग्निः कामचरणान्तपशाध्वनन्तीं वैरोचनीं कर्मफलेषुष्काणां दुर्गां देवीं शरणमहं प्रवध्य सुतरस तरसे नमः अग्ने त्वम्पारगानव्योऽस्मान् स्वस्ति फलत दुर्गाणि विश्वाः पूष्टपृथ्वी बहुलान वर्वीभवा कौतागतनगागसंयोः विश्वानिनो दुर्गः जातवेदस्य भिन्ननाभातुपाति परुषे अग्ने अत्रवन्मनसागरणानो अस्माकं बोद्धविदातनून कन्याकुमारचोदगा समर्पयामि। सहस परमा देवि शुभमूलाशदाङ्गुरा सर्वगुं हरतुमे पापं दूर्गा दुःस्वप्ननाशने। भगवत् प्रसादं भगवते प्रसादं शिरसां धारयामि। చిన్న చూడు ఏడు కావాలి అమిత్ అటు చూడు మైక్ అంటారా మైక్ ఆల్